वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ध्यान शिवहरिशङ्कर नमामि शङ्कर शिवशङ्कर शम्भो हे गिरिजापति भवानि शङ्कर शिवशङ्कर शम्भो श्रीकालभैरवाष्टकस्तोत्र ॐ देवराजसेव्यमानपावनाघ्रिपङ्कजम् व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे भानुकोटिभास्वरं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रवं प्रभु काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं चारुविग्रहं भक्तवत् स्थितं समस्तलोकविग्रहम् विनिक्वमन्मनोज्ञ हेमकिङ्किनीलसट्कटीं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणं काशिकापुरादिनाथकालभैरवं भजे अट्टहास दृष्टिपातन ष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिका भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावाससोलपुण्यपापशोधकं विभुम् नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथकालभैरवं भजे ॐ देवराजसेव्यमानपावनाघ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमिसितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु काशिकापुराधिनातकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं स्थितं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेमकिङ्किनीलसट्कटीं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिका भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणम् काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावास सोलपुण्यपापशोधकं विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ कालभैरवे ओ देंवराज सव्यमनाघ्रिपंकज व्यालज्ञसूत्रंदुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काल कालभैरव भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमिसितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथ काल भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुविचित्रताण्डवप्रियम् काल भैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं विग्रहं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेम किङ्किनीलसटकटीं काशिकापुराधिनाथ भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदृष्टमोक्षणं काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं अष्टसिद्धिदायकं कपालमालिकन्दरं काशिका भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावाससोलपुण्यपापशोधकं विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ भजे ओ देवराज सव्यमनाघ्रिपंकज व्यालज्ञसूत्रंदुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काशिकापुराधिनाथ कालभैरव भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु विचित्रताण्डवप्रियम् काशिकापुराधिनातकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं स्थितं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेमकिङ्किनीलसट्कटीं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणम् काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावास सोलपुण्यपापशोधकं विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ भजे ओ देवराज सव्यमनाघ्रिपंकज व्यालज्ञसूत्रंदुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काशिकापुराधिनाथ कालभैरव भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमिसितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथ काल भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु काशिकापुराधिनाथ कालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं विग्रहं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेम किङ्किनीलसटकटीं काशिकापुराधिनाथ भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदृष्टमोक्षणं काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं अष्टसिद्धिदायकं कपालमालिकन्दरं काशिका पुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावाससोलपुण्यपापशोधकं विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ भजे ओ देंवराज सव्यमनाघ्रिपंकज व्यालज्ञसूत्रंदुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काशिकापुराधिनाथ कालभैरव भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु काशिकापुराधिनातकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं स्थितं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेमकिङ्किनीलसट्कटीं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणम् काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावास सोल विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ भजे ओ देंवराज सव्यमनाघ्रिपंकज व्यालज्ञसूत्रंदुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काशिकापुरादिनाथ कालभैरव भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमिसितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं शूलमक्षरं काल भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु विचित्रताण्डवप्रियम् भजे क्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं स्थितं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेमकिङ्किनीलसटकटीं काशिकापुराधिनाथ कालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदृष्टमोक्षणं काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं अष्टसिद्धिदायकं कपालमालिकन्दरं काशिका पुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावाससोलपुण्यपापशोधकं विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ भजे ओ देंवराज सव्यमनाघ्रिपंकज व्यालज्ञसूत्रंदुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काशिकापुरादिनाथ कालभैरव भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु विचित्रताण्डवप्रियम् काशिकापुराधिनातकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं स्थितं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेमकिङ्किनीलसट्कटीं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणम् काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावास सोल विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ भजे ओ देंवराज सव्यमनाघ्रिपंकज व्यालज्ञसूत्रंदुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काशिकापुरादिनाथ कालभैरव भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमिसितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथ काल भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु विचित्रताण्डवप्रियम् काशिकापुराधिनाथ भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं विग्रहं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेम किङ्किनीलसटकटीं काशिकापुराधिनाथ भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनातकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदृष्टमोक्षणं काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं अष्टसिद्धिदायकं कपालमालिकन्दरं काशिका भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावाससोलपुण्यपापशोधकं विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ भजे ओ देंवराज सव्यमनाघ्रिपंकज व्यालज्ञसूत्रंदुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काशिकापुरादिनाथ कालभैरव भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपानिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु काशिकापुराधिनातकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्स्थलं स्थितं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेमकिङ्किनीलसट्कटीं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकम् अधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षणम् काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावास सोल विभुम् नीति मगकोविद पुरातन जगत्पतिम काशिपुराधिनाथ कालभैरव भजे ओ दन पावनाघ्रिपंकज व्यालज्ञसूत्रुशेखर कृपाकर नारदादिगिवृंदवंद दिगंबरम काशिकापुरादिनाथ कालभैरव भजे भानुकोटिभास्वरं भवाब्दितारकं परं नीलकण्ठमिसितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथ काल भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुविचित्रताण्डवप्रियम् भजे भुक्तिमुक्तिदायकं प्रशस्त चारु विग्रहं समस्तलोकविग्रहं विनिक्वमन्मनोज्ञ हेम किङ्किनीलसटकटीं काशिकापुराधिनाथ भजे धर्मसेतुपालकम् अधर्ममार्गनाशकम् कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमङ्गलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदृष्टमोक्षणं काशिकापुरादिनाथकालभैरवं भजे अट्टहास भिन्नपद्मजाङ्गकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्नशासनम् अष्टसिद्धिदायकं कपालमालिकन्दरं काशिका पुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशिकावाससोलपुण्यपापशोधकं विभुम् नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ये प्रयन्ति कालभैरवाङ्गिसन्निधि ध्रुवम् इति श्रीमत् श्रीशङ्कराचार्यविरचितम् श्रीकालभैरवाष्टकं सम्पूर्णम्